पत्रद्वारा संस्कृतं चतुर्थी परीक्षा कोविदः पाठ्यपुस्तकं प्रथमः पाठः। संस्कृत साहित्य परिचयः। नवदशं पृष्ठं नाटकम्। अस्मिन् विभागे नाटकस्य परिचयः अस्ति। तत्र के बिन्दवः? नाटकम् इति दृश्यकाव्यम् अस्ति। दृश्यकाव्यम् इत्युक्ते रूपकम्। रूपकम् इति शब्दः नाट्यशास्त्रे अस्ति। नाट्यशास्त्रं भरतमुनिना विरचितम्। रूपकस्य 10 प्रकाराः सन्ति। तत्र एकं नाटकम् अस्ति। किन्तु नाटकम् अतीव लोकप्रियम्, अतः सर्वेषां रूपकाणां कृते वयं नाटकम् इति एव शब्दस्य उपयोगं कुर्मः। अत्र पश्यामः 10 रूपकाणि। कथं रूपकाणां प्रकाराः सन्ति। प्रथमम् अस्ति नाटकम्। अत्र 5 वा 10 वा अंकसंख्या अस्ति। नायकः धीरोदात्तः देवः अथवा राजा अस्ति। एकः एव नायकः अस्ति। कथावस्तु इतिहासपुराणेषु प्रसिद्धम् अस्ति। अत्र रसः, शृङ्गारः, वीरः वा। उदाहरणम् अभिज्ञानशाकुन्तलम् इति नाटकं प्रसिद्धम्। प्रकरणम् अत्र अंकानां संख्या 10 अस्ति। एकः धीरप्रशान्तः नायकः अस्ति। नायकः अमात्यः वा वणिक् अस्ति। तत्र कथावस्तु लौकिकम् अथवा कल्पितम्। शृङ्गारः, रसः, मृच्छकटिकम् इति प्रकरणस्य उदाहरणम्। बाणः अत्र अंकसंख्या एका एव। एकः एव अंकः अत्र अस्ति। नायकः विटः। एकः एव नायकः। कथावस्तु कविकल्पितम्। वीररसः अस्ति। लीला मधुकरम् इति बाणस्य उदाहरणम्। व्यायोगः अत्रापि एकः एव अंकः, एकः एव धीरोदात्तः नायकः। इतिहासपुराणेषु प्रसिद्धं कथावस्तु। रसः हास्यः वा, शृङ्गारः वा, शान्तः वा। सौगन्धिकाहरणम् इति उदाहरणम् अथवा मध्यमव्यायोगः इति उदाहरणम्। भासस्य मध्यमव्यायोगः। अत्र मध्यमः इत्युक्ते भीमः। भीमः तथा तस्य पुत्रः घटोत्कचः, एतयोः संगमः अस्मिन् व्यायोगे दर्शितः। अन्यः प्रकारः समवकारः। अत्र अंकानां संख्या 3। 3 अंकाः सन्ति। अत्र 12 वा नायकाः सन्ति। इत्युक्ते बहवः नायकाः सन्ति। नायकाः देवताः सन्ति अथवा मानवाः सन्ति। इतिहासपुराणेषु प्रसिद्धम् अत्र कथावस्तु अस्ति। वीरः, रसः अस्ति। यथा समुद्रमन्थनम् इति समवकारे समुद्रमन्थनं कृत्वा देवाः अमृतं प्राप्तवन्तः इति कथा अस्ति। डिमः अत्र अंकसंख्या 4। 16 वा नायकाः सन्ति। विविधाः नायकाः सन्ति। इतिहासपुराणेषु प्रसिद्धं कथावस्तु अस्ति। रौद्रः रसः अस्ति। यथा त्रिपुरदाहः। अत्र भगवता शङ्करेण
त्रिपुरासुरस्य त्रिपुराणां वा विनाशः कृतः एषा कथा अस्ति। इह मृगः, अत्र चत्वारः अंकाः, एकः वा नायकः, षड् वा नायकाः, ऐतिहासिकं वा कल्पितं वा कथावस्तु, शृङ्गारः रसः, कुसुमशेखर विजयादिः। अत्र इहामृगस्य उदाहरणम्। अंकः, मराठी भाषया वयम् एकांकिका इति वदामः। एषः अंकः, अत्र एकः एव अंकः अस्ति। अत्र साधारणः पुरुषः एकः नायकः अस्ति। इतिहासपुराणेषु प्रसिद्धं कथावस्तु अस्ति। करुणः रसः अस्ति। उदाहरणं शर्मिष्ठा ययातिः। वीथि इति रूपके एकः एव अंकः, साधारणः पुरुषः नायकः अस्ति। कथावस्तु कविकल्पितम् अस्ति। शृङ्गारः रसः, मालविका इति वीथि रूपकस्य उदाहरणम्। प्रहसनम्, अत्र एकः एव अंकः, एकः एव साधारणः पुरुषः अत्र नायकः। कविकल्पितम् अत्र कथावस्तु। हास्यः रसः, कन्दर्पकेलिः इति प्रहसनस्य उदाहरणम्। प्रहसनं तु वयं जानीमः, यतः आधुनिककाले अपि हास्यरसयुक्तं प्रहसनम् एक अंकयुक्तं तत्र बहुविधं प्रहसनं वयं दूरदर्शने पश्यामः, अतः वयं प्रहसनं जानीमः। एवं अत्र रूपकाणां 10 प्रकाराः सन्ति, अतः 10 रूपकं संस्कृते प्रसिद्धम्। उदाहरणरूपेण इदानीं 20तमं पृष्ठम्। उदाहरणरूपेण अधः कश्चन नाटकभागः दत्तः अस्ति। एषः भागः कालिदासविरचितात् अभिज्ञानशाकुन्तल नामकात् नाटकात् उद्धृतः। अधुना एषः परिच्छेदः अस्ति, नाट्यपरिच्छेदः। अधुना वयं पठामः। अत्र महाकवि कालिदासस्य अभिज्ञानशाकुन्तलम् इति नाटकात् एकः परिच्छेदः स्वीकृतः अस्ति। अत्र कीदृशी कथा अस्ति पश्यामः। दुष्यन्तः राजा अस्ति। शकुन्तला मेनकायाः अप्सरसः कन्या अस्ति। कण्वः महर्षिः तां कन्यां पालितवान्। राजा महर्षेः आश्रमं गतवान्। शकुन्तलायाः परिचयः अभवत्। तयोः गान्धर्वविवाहः अभवत्। तदानीं महर्षिः आश्रमे न आसीत्। अनन्तरं राजा स्वगृहं पुनः प्रत्यागतवान्। शकुन्तला पितृगृहे एव आसीत्। यदा कण्वः महर्षिः गृहं प्रत्यागतः, तपोवनं प्रत्यागतः, तदा सः ज्ञातवान् शकुन्तलायाः विवाहः दुष्यन्तेन सह अभवत्। अतः सः स्वकन्यां पतिगृहं प्रेषयति। तस्मात् पूर्वं शकुन्तला
दुष्यन्तस्य स्मरणे मग्ना आसीत् तदानीं दुर्वासः महर्षिः तत्र उपस्थितः। शकुन्तला अतिथिसत्कारं स्वागतं न कृतवती। सा स्वस्य विचारे मग्ना आसीत्। किन्तु दुर्वासः शीघ्र कोपयुक्तः। अतः सः शापं दत्तवान्। यः भवती यस्य स्मरणं करोति सः भवतीं विस्मरिष्यति। एवं शापं दत्तवान्। शकुन्तलायाः सखीद्वयं शापं शृणोति। महर्षेः क्षमायाचनां करोति। तदा दुर्वास महर्षिः उशापं कथयति। सः वदति यदि स्मरणार्थं किञ्चित् वस्तु अस्ति तर्हि तस्य दर्शनेन पुनः शकुन्तलायाः स्मरणं भविष्यति। अनन्तरं शकुन्तला पतिगृहं गच्छति। राजा दुष्यन्तः शापस्य प्रभावकारणात् तां विस्मरति। एषा मम पत्नी नास्ति इति वदति। तदानीं शकुन्तला ततः दूरं गच्छति। तस्याः माता मेनका तां नयति। अनन्तरं एकस्मिन् दिने एकः धीवरः राजमुद्रिकाम् अङ्गुलीयकं प्राप्नोति। यदा राजा दुष्यन्तः अङ्गुलीयकं पश्यति तदा स्मरति अहम् अङ्गुलीयकं शकुन्तलायै दत्तवान्। किन्तु यदा सा शकुन्तला राजगृहम् आगतवती तदानीम् अहं तां विस्मृतवान्। तां पत्नीरूपेण न स्वीकृतवान्। अतः सः पश्चात्तापं करोति। अनन्तरं इन्द्रस्य साहाय्यार्थं राजा स्वर्गं प्रति गच्छति। युद्धं कृत्वा राक्षसानां पराभवं कृत्वा पुनः इन्द्रस्य रथेन दुष्यन्तः प्रत्यागच्छति। तदानीम् एकः आश्रमः अन्तराले अस्ति। मारीच महर्षेः एषः आश्रमः। राजा दर्शनं कर्तुं गच्छति। तदानीं सः तत्र पश्यति एकः बालकः उपविश्य सिंहशावकेन सह खेलति। कः एषः बालकः इति जिज्ञासा भवति। अतः राजा तत्र स्थित्वा पश्यति। तदानीं तापसी तत्र आगच्छति। तापसी वदति भोः महोदय कृपया एतं सिंहशावकं मोचयतु। एषः बालकः सिंहशावकं पीडयति। अतः राजा अग्रे गच्छति। राजा किं वदति इति वयं पठामः।
दुष्यन्तः अयि भोः महर्षिपुत्र किमिति आश्रमविरुद्धम् आचरति भवान्? अरे महर्षिपुत्रा, आपण आश्रमाच्या विरुद्ध आचरण करत आहात. आश्रमाच्या विरुद्ध आचरण काय? तपोवनामध्ये कोणत्याही प्राण्याला कस्यापि जीवस्य पीडा न करणीया इति नियमः. तपोवने कस्यापि जीवस्य पीडा न करणीया, न पीडनीयम्. अतः एषः बालकः यदि सिंहशावकं पीडयति एतत् आश्रमविरुद्धम् आचरणम्. दुष्यन्तः वदति, भोः महर्षिपुत्र, एवम् आश्रमविरुद्धम् आचरणं मा करोतु इति. तदा तापसी किं वदति? तापसी वदति, भद्रमुख, न खलु अयं ऋषिकुमारः. अहो महाशय, हा काही ऋषींचा मुलगा नाहीये. यतः एतत् तपोवनम् अंतराले अस्ति, अत्र सर्वे ऋषयः निवसन्ति. अतः राजा चिन्तयति एषः बालकः ऋषेः बालकः, ऋषिकुमारः अस्ति. किन्तु तापसी वदति एषः ऋषिकुमारः नास्ति. तदा राजा पृच्छति बालकम् उपलालयन्, अथ कः अस्य व्यपदेशः? राजा सिंहशावकं मोचयति. ततः बालकस्य उपलालनं करोति, मस्तके स्पर्शं करोति, पृच्छति कः एतस्य वंशः. मुलाचे लाड करत विचारतो, तर याचा वंश कोणता? तापसी वदति पुरुवंशः. तापसी उत्तर देते पुरुवंशः. आता हा क्षत्रिय कुळातला राजघराण्यातला मुलगा आहे हे राजाला कळतं. पुरुवंशः राजा आत्मगतं कथम्? एकान्वयः नाम प्रकाशम न पुनः आत्मगत्या मानुषाणाम् एषः विषयः. जेव्हा तापसीचं उत्तर ऐकतो तेव्हा राजा स्वगत म्हणतो. स्वगत असा शब्द पाहिजे तिथे. स्वागतम इति न योग्यम, स्वगतम इति आवश्यकम. पुस्तके यदि प्रिंटिंग मिस्टेक अस्ति तत्र मुद्रण दोषः अस्ति चेत् सम्यक् कुर्वन्तु. स्वगतम, स्वगतम इत्युक्ते किम्? एषा रङ्गसूचना अस्ति. रङ्गसूचना इति किम्? लेखकः इच्छति यत् तादृशम् अभिनयं नटः करोतु. अतः लेखकः सूचनां लिखति. स्वगतम् इत्युक्ते नटः स्वमनसि चिन्तयति. इत्युक्ते राजा स्वमनसि चिन्तयति. किं चिन्तयति? राजा स्वतःच्या मनाशी विचार करतोय, हा माझ्याच घराण्यातला आहे. आता जेव्हा यदा एवं स्वगतम अस्ति तदा सः नटः एवं अभिनयं करोति येन प्रेक्षकाः जानीयुः एषः स्वस्य मनसि चिन्तनं करोति. तथा रङ्गमञ्चे उपस्थिताः अन्ये नटाः अपि एवं अभिनयं कुर्वन्ति येन ते एतस्य मनसि प्रचलितान् विचारान् न जानन्ति इति दर्शयन्ति. इदानीं द्वितीयं वाक्यं प्रकाशम, उघडपणे, मोठ्याने. मनातले विचार आहेत तर ते हळू बोलायला हवेत, इतरांना ऐकू जाता कामा नये. पण जे वाक्य सगळ्यांना उद्देशून आहे ते मोठ्याने म्हणायला हवं. अतः उच्च स्वरात. एतद् वाक्यं प्रकटम् रंगमंचे अन्ये जनाः श्रोतुं शक्नुवन्ति. एवं एतद् वाक्यं किम् उक्तम्? पण माणसांसाठी स्वतः या ठिकाणी पोहोचणे संभव नाही. एषः आश्रमः अंतराले अस्ति. स्वर्गः तथा पृथिवी एतयोः मध्यभागे एषः आश्रमः अस्ति. कः अपि मानवः तत्र गन्तुं न शक्नोति.
एषः बालकः कथम् आगतवान्? यदि सः ऋषिकुमारः नास्ति, सः स्वयम् आगन्तुं न शक्नोति। एषः राजा दुष्यन्तः अपि स्वयं न आगतवान्, इन्द्रस्य रथेन सह आगतवान्। इन्द्रः रथेन तां राजा दुष्यन्तं राजानं स्वर्गं प्रति आनीतवान्। अतः सः गमनसमये एतम् आश्रमं दृष्टवान्, तत्र गतवान् च। तापसी वदति, यथा भद्रमुखो भणति, अप्सरस संबंधेन अस्ति जननी अत्र देवगुरोः तपोवने प्रसूता। महाशय, तुम्ही म्हणता ते योग्य आहे. अप्सरेच्या नात्यामुळे याच्या आईने याला इथे देवांचे पिता कश्यप ऋषी यांच्या तपोवनामध्ये जन्म दिला आहे. म्हणजे हा राजघराण्यातला बालक इथे आला, त्याचं कारण काय आहे? त्याच्या आईने त्याला इथे जन्म दिलाय म्हणून तो इथे आहे. त्याची आई इथे कशी आली? त्याची आई इथे आली कारण तिचं नातं अप्सरेशी होतं. अप्सरा तिला इथे घेऊन आली. का सा अप्सरा? सा अप्सरा मेनका शकुंतलायाः माता. अतः माता मेनका शकुंतला अत्र महर्षेः आश्रमं प्रति आनीतवती. राजा आत्मगतं हन्त द्वितीयमिदम् आशाजननम्. प्रकाशम अथ सा तत्र भवति किमाख्यस्य राजर्षेः पत्नी स्वगत. अहो, हे तर दुसरे आशा उत्पन्न करणारे कारण आहे. आता हे स्वतःच्या मनाशी बोलतोय. स्वगतः विचारः अस्ति, चिन्तनं करोति मनसि. इदानीम् आशा अस्ति तस्य. का आशा? एषः मम एव पुत्रः इति आशा अस्ति. कथं? तस्य एव वंशस्य बालकः, कुरुवंशस्य बालकः. अन्यच्च तस्य हस्ते चक्रवर्ती लक्षणम् अपि अस्ति. राजा चक्रवर्ती पुत्रं प्राप्नोति इति आशीर्वचनम् अस्ति, इति वरः अस्ति. अतः राजा चिन्तयति एषः मम एव पुत्रः भवेत् कदाचित्. पश्यामः. अनन्तरं शकुन्तलायाः अपि संबंधः अप्सरसम्बन्धः अस्ति. अतः राजा चिन्तयति द्वितीयमिदम् आशाजननम्. हे तर दुसरे आशा उत्पन्न करणारे कारण झाले. प्रकाशम उघडपणे उच्च स्वरात. तर त्या आदरणीय महोदया कोणत्या राजर्षींच्या पत्नी आहेत? अधुना एतस्य बालकस्य पितुः नाम किम् इति राजा प्रष्टुम् इच्छति. अतः सः पृच्छति, कस्य राजर्षेः पत्नी सा? एतस्य माता, एतस्य बालकस्य माता इति पृच्छति. तदा द्वितीया तापसी उत्तरं वदति, कः तस्य धर्मदार परित्यागिनः नाम संकीर्तयितुं चिंतयति. आपल्या धर्मपत्नीचा त्याग करणाऱ्या त्या माणसाचं नाव तरी कसं घ्यावं? एवं सा तस्य बालकस्य पितुः नाम न वदति. यतः बालकस्य पिता बालकस्य मातुः परित्यागं कृतवान्. धर्मदार परित्यागिनः नाम संकीर्तयितुं न इच्छति. इदानीं राजा बालकस्य पितुः नाम न जानाति, किन्तु सः जानाति अस्य बालकस्य पिता बालकस्य मातुः परित्यागं कृतवान्. यथा अहं शकुन्तलायाः परित्यागं कृतवान् तथा. अतः सः राजा स्वगतं वदति, इयं खलु कथा मामेव लक्षीकरोति. स्वतःच्या मनाशी म्हणतो, अरे ही गोष्ट तर मलाच सूचित करते. ही कथा जी चालली आहे यांची, ती कथा माझीच कथा आहे असं वाटतंय. द्वितीया तापसी.
प्रविश्य मृण्मयूरहस्ता। इदानीं द्वितीया तापसी यदा आगच्छति तस्याः हस्ते क्रीडनकम् अस्ति। किं क्रीडनकं? मृण्मयूर, मृत्तिकायाः मयूरः खेलितुं क्रीडितुम् अस्ति। सा वदति सर्वदमन् शकुन्तलावण्यं प्रेक्षस्व। इदानीं यदा सा वदति हातात मातीचा मोर घेऊन प्रवेश करत, अरे सर्वदमन शकुन्तलावण्य पहा। तेन किं भवति? तस्याः शब्दे शकुन्तला इति अक्षराणि सन्ति। बालकः अत्र तत्र पश्यति सदृष्टिक्षेपं। कुत्र वा मम माता? माझी आई कुठे आहे? तदा उभे